श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। श्रीगुरुभ्यो नमः। दर्शनव्याख्यानमालायां वेदान्तशास्त्रस्य अनेके सिद्धान्ताः अस्माभिः ज्ञाताः। तत्र पूर्वस्मिन् व्याख्याने वेदान्तशास्त्रे कति प्रमाणानि प्रतिपादितानि, तेषां क्व उपयोगः इत्यर्थः दर्शितः। यद्यपि 6 प्रमाणानि वेदान्ते अङ्गीकृतानि सन्ति, तथापि तत्र मुख्यं प्रामाण्यं भवति श्रुतेः। श्रुतिरेव परमं प्रमाणं। यदा प्रमाणान्तरेण सह विरोधः आयाति तदानीम् इतरेभ्यः सर्वेभ्यः प्रत्यक्ष अनुमानादिभ्यः श्रुतिरेव प्रबलं प्रमाणम्। श्रुतिः इत्युक्तौ यथा इदानीं मीमांसाशास्त्रेपि धर्मे श्रुतिरेव प्रमाणम् इत्युच्यते। किन्तु अत्र श्रुतिशब्देन किं विवक्षितं? न कर्मकाण्डगतः कश्चन वाक्यविशेषः अत्र नाभिप्रेतः, किन्तु श्रुतिर्नाम उपनिषत्। सर्वाः उपनिषदः आत्मैकत्वप्रतिपादिकाः। तत्र इदमेव वाक्यम् आत्मैक्यं प्रतिपादयति अन्यन्न इति न, सर्वाण्यपि वाक्यानि आत्मैकत्वपराणि भवन्ति। तच्च साक्षात् परम्परया कथम् इति अस्माभिर्ज्ञातव्यम्। अत एव भगवान् सूत्रकारः शास्त्रे एवं सूत्रयामास, तत्तु समन्वयात् इति। तस्य अर्थः कः? तद् ब्रह्म सर्वज्ञं सर्वशक्ति शास्त्रादेव प्रमाणादवगम्यते। शास्त्रं वेदः, उपनिषत्। समन्वयात् इति हेतुः दर्शितः। ब्रह्म शास्त्रप्रमाणकम् इति तत्र प्रतिज्ञा। हेतुः कः? समन्वयात्, सम्यक् अन्वयः समन्वयः इति तस्य अर्थः। तर्हि कोऽयं समन्वयः? किं नाम अत्र सम्यक्त्वमन्वये इत्युक्तौ तात्पर्यविषयत्वं। तथा च शास्त्रस्य तात्पर्यम् अद्वितीये ब्रह्मणि। यस्मात् ब्रह्म शास्त्रस्य तात्पर्यविषयः तस्मात् ब्रह्म शास्त्रप्रमाणकम्। एवञ्च अद्वितीयं ब्रह्म शास्त्रप्रमाणकम्। मया पुनरुच्यते, अत्र शास्त्रं नाम अन्यद् यत्किञ्चित् व्याकरणशास्त्रं न्यायशास्त्रम् इत्येव न मन्तव्यं। सर्वत्रापि वेदान्तशास्त्रे शास्त्रशब्दस्य अर्थः भवति उपनिषत्। एवञ्च ब्रह्म शास्त्रप्रमाणकम् इति प्रतिज्ञायां हेतुरुच्यते शास्त्रतात्पर्यविषयत्वात्। अत्र व्याप्तिः का? यत् यच्छास्त्रतात्पर्यविषयकं तत्तत्प्रमाणकम्। अर्थात् यस्य शास्त्रस्य यस्मिन् अर्थे तात्पर्यं वर्तते सः प्रमेयः तच्छास्त्रविषयकः, तच्छास्त्रप्रमाणकः। तत्र दृष्टान्तः उच्यते, यथा कर्मवाक्यप्रमेयो धर्मः इति। अर्थात् कर्मकाण्डगतवाक्यानां तात्पर्यं वर्तते धर्मे। अतः धर्मे किं प्रमाणम् इत्युक्तौ कर्मकाण्डगतवाक्यरूपः वेदभागः। एवञ्च प्रकृते ब्रह्मशास्त्रप्रमाणकं शास्त्रतात्पर्यविषयत्वात् इत्युक्तम्। अद्वितीयब्रह्मबोधकाः उपनिषदि विद्यमानाः यावन्तः वाक्यविशेषाः, तत्र एकैकमपि वाक्यमादाय विचारयामश्चेदपि अनेकधा उदाहर्तुं शक्यते। तथापि क्वचित् वाक्येषु अत्यन्तं स्फुटम् इदम् ऐक्यं भासते। अतः सत्स्वपि बहुषु वाक्येषु वेदाः 4 इति कारणेन सर्वस्यापि वेदस्य अस्मिन् अर्थे तात्पर्यम् इति दर्शयितुं 4 अपि वेदेभ्यः एकैकं वाक्यमुद्धृत्य इदं महावाक्यम् इत्युच्यते। एवञ्च 4 महावाक्यानि भवन्ति एकैकस्याम् उपनिषदि अथवा एकैकस्मिन् वेदे विद्यमानम्। अत्र महावाक्यम् इत्यस्य कोऽर्थः?
बहुदीर्घं वाक्यते इत्यर्थो न। किन्तु यानि वाक्यानि अखण्डब्रह्मबोधकानि तानि महावाक्यानि इति वेदान्ते परिभाषितम्। अतः अन्यादृशं यः न भवति। यथा मीमांसाशास्त्रे तत्र अंगांगिबोधकवाक्यानि भवन्ति। यथा दर्शपूर्णमासाभ्यां स्वर्गकामो अजेत इत्युक्तौ तत्र परस्परम् आकांक्षा वर्तते। दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इत्युक्तौ कथं भावयेत् इति आकांक्षा जायते। तस्मिन् प्रकरणे तत्र प्रयाजाद्यङ्गजातं पठितं। पञ्चप्रयाजाः इत्युच्यन्ते। तदानीं तेषामपि आकांक्षा वर्तते किमस्माभिर्भावनीयम् इति। एवञ्च प्रयाजाद्यङ्गजातस्य प्रधानाकांक्षा वर्तते, प्रधानवाक्यबोधितस्य यागस्य अंगाकांक्षा वर्तते। तदानीं यद्यपि एकैकस्मादपि वाक्याद् एकैकः अर्थः बोध्यते, तथापि अनयोः परस्परम् आकांक्षावशात् पुनः सम्बन्धो जायते। इयमेव एकवाक्यता इत्युच्यते। यद्यपि तेषां स्वस्व अर्थः बोधितः, तथापि आकांक्षावशात् वाक्यान्तरेण सह सम्बन्धो भवति। तथा च प्रयाजाद्यङ्गबोधकवाक्यानां प्रधानयागबोधकवाक्यस्य च आकांक्षावशात् योऽयं सम्बन्धः सा एकवाक्यता इत्युच्यते। तदेव उक्तं स्वार्थबोधे समाप्तानाम् अंगांगित्वाद्यपेक्षया वाक्यानाम् एकवाक्यत्वं पुनः संहत्य जायते। इदं यत् अंगजातबोधकवाक्यैः एकवाक्यतापन्नं प्रधानकर्मबोधकं वाक्यम् एतत्तु महावाक्यम् इति तत्र उच्यते। तादृश अर्थः इह न ग्राह्यः। अखण्डब्रह्मबोधकानि वाक्यानि महावाक्यानि। तानि च कति सन्ति इत्युक्तौ प्रागुक्तरीत्या एकैकस्य वेदस्य एकैकं वाक्यं स्वीकृतं। तत्र ऋग्वेदीय ऐतरेयोपनिषदि श्रूयते प्रज्ञानं ब्रह्म इति। तथैव यजुर्वेदीय बृहदारण्यकोपनिषदि अहं ब्रह्मास्मि। सामवेदीय छान्दोग्योपनिषदि तत्त्वमसि। अथर्ववेदीय माण्डूक्योपनिषदि वर्तते अयमात्मा ब्रह्म। तथा च इमानि चत्वारि महावाक्यानि। एतेषां मध्ये एकस्य तु प्राधान्याद् बहुत्र तस्य अर्थः विचार्यते। तद्वाक्यं भवति तत्त्वमसि। इदं हि उपदेशात्मकं वाक्यम्। इदं वाक्यमाश्रित्य शास्त्रे बहुधा विचारः क्रियते, आक्षिप्यते, समाधीयते। कथम् इदं वाक्यं प्रवृत्तम् इति आदौ विचारयामः। तत्त्वमसि इति इदं वाक्यं छान्दोग्योपनिषदि षष्ठाध्याये श्रूयते। तत्र एवं कथा प्रसक्ता। श्वेतकेतुः इति कश्चन बालः गुरुकुलान् निवृत्तः। निवृत्तः सन् सः अनूचानमानि स्तब्ध एयाय इत्युक्तं। गर्विष्ठः आगतः। अध्ययनं समाप्तं, महज्ञानं मया आसादितम् इति। तदा पुत्रस्य इमं भावम् आलक्ष्य तं सन्मार्गे आनेतुं पिता तं पप्रच्छ, उत तमादेशम् अप्राक्ष्यः येनाश्रुतं श्रुतं भवति, अमतं मतम्, अविज्ञातं विज्ञातम् इति। गुरुकुले त्वया अधीतं, किन्तु एकः विषयः भवता ज्ञायते। कः सः विषयः? यस्य एकस्य ज्ञानेन सर्वमन्यज्ञातं भवति, तदेकं किम् इति किं भवान् जानाति इति पृच्छति। तदा श्वेतकेतुः तम् अर्थं न जानाति स्म। तदा स्वयं पिता एव तं पुत्रम् उपदिशति। तर्हि तदेकं किम्? एकविज्ञानेन सर्वविज्ञानम् इत्युक्तौ तदेकं ब्रह्म। तत दृष्टान्तविधया मृत् इत्यादयः आगताः। एवञ्च यथा घटादीनाम् उपादानं मृत्, एवं प्रपञ्चस्य उपादानं ब्रह्म। अतः तत्र किं कृतं तस्मिन् प्रकरणे? सर्वमपि इदं जगत् ब्रह्मणः सृष्टं, तस्मात् ब्रह्मा भिन्नम् इत्यर्थः बोधितः। अतः तत्र
ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतु इति वाक्यं श्रूयते। हे श्वेतकेतु, इदं सर्वं जगत् ब्रह्मात्मकं, ब्रह्मैव अस्य जगतः आत्मा, तत्त्वमसि, तद्यद् ब्रह्म जगत्कारणं, जगत्कारणत्वेन पूर्वं सदेव सौम्येदमग्र आसीत् इत्यादिना प्रकृतं, तदेव अद्वितीयं ब्रह्म त्वमसि। त्वम् आत्मानं संसारी इति भावयसि, तत्तथा न, त्वं न संसारी न जीवः, कस्तर्हि त्वं तदसि। यज्जगत्कारणम् अद्वितीयं ब्रह्म तदेव त्वमसि इति जीवब्रह्मणोः ऐक्यम् इह बुबोध इषितम्। अत्र कथम् अन्वयः भवति इति ज्ञातव्यम्। वाक्यस्य तात्पर्यं मया वर्णितं, प्रसङ्गः वर्णितः। एकैकं पदमादाय विचारयामः। कथं पदानि सन्ति अस्मिन् वाक्ये? तत् त्वम् असि, अस्य अर्थः कः? तत् त्वम् असि। तत् इति पदेन ब्रह्म बोध्यते, त्वम् इति पदेन जीवः बोध्यते। तयोः तत्त्वं पदयोः सामानाधिकरण्यं वर्तते। अतः प्रथमं किं कर्तव्यं? पदार्थः ज्ञातव्यः। वाक्यार्थज्ञानं पदार्थज्ञानपूर्वकं। तर्हि तत्त्वं पदयोः अर्थः कः इति विचार्यमाणे वेदान्ते यानि केवलं त्वं पदस्य अर्थात् जीवस्य, त्वं पदार्थस्य जीवस्य अथवा तत्पदार्थस्य ब्रह्मणः तथा तत्पदार्थस्य अथवा त्वं पदार्थस्य स्वरूपं यानि वाक्यानि बोधयन्ति तानि अवान्तरवाक्यानि इत्युच्यन्ते। तत्त्वमसि इति तु महावाक्यं, तद्गतपदार्थबोधकम् एकैकमपि वाक्यं तत्तु अवान्तरवाक्यम् इत्युच्यते। तर्हि तत्त्वम् असि इति तु तयोः सामानाधिकरण्यात् प्राप्तम् अभेदम् अनुवदति। अतः अनयोः अर्थः अस्माभिर्विचारणीयः। तत् त्वम् इत्यनयोः कथम् अर्थः वर्णनीयः? एवं विचार्यमाणे श्रुतिरेव या श्रुतिः तयोः ऐक्यं बोधयति तत्त्वं पदार्थयोः, सा एव तयोः स्वरूपमपि बोधयति। यथा इदानीं तत्पदस्य अर्थः पूर्वं दर्शितः, सत्यं ज्ञानमनन्तं ब्रह्म इत्यादीनि यानि वाक्यानि सन्ति तानि तत्पदार्थस्य ब्रह्मणः स्वरूपं बोधयन्ति। तेषाम् अवान्तरवाक्यम् इति नाम। एवमेव त्वं पदार्थस्य जीवस्य यानि वाक्यानि स्वरूपं वर्णयन्ति तेषामपि तथैव अवान्तरवाक्यानि संज्ञा। यथा कथम आत्मीति, योऽयं विज्ञानमयः प्राणेषु हृद्यन्तर्ज्योतिः पुरुषः दृष्टेर्द्रष्टा। एतानि वाक्यानि त्वमर्थस्य अर्थात् जीवस्य स्वरूपं बोधयन्ति। अतः तत्पदार्थो ब्रह्म, त्वं पदार्थो जीवः। एतदर्थबोधकं पदद्वयमिदम्। अत्र पदद्वयस्यापि सामानाधिकरण्यं श्रूयते। तत्र उभयमपि समानायां विभक्तौ वर्तते। तत् त्वम् इति पदद्वयं। सामानाधिकरण्यं कुत्र भवति? अनेकत्र भवति। तत्र मुख्यः अर्थः भवति अभेदः। अभेदे सति सामानाधिकरण्यम्। अर्थात् यत्र पदार्थयोः ऐक्यं तत्र तत्पदार्थबोधकपदे अथवा पदार्थबोधकानि पदानि एकस्यां विभक्तौ भवन्ति। एवञ्च पदयोः अथवा पदानां सामानाधिकरण्ये सति पदार्थानाम् अथवा पदार्थयोरैक्यम्। तत्र दृष्टान्ततया इदमपि प्रसिद्धं वाक्यम् उदाह्रियते, सोऽयं देवदत्तः। अत्रापि पदयोः सामानाधिकरण्यं वर्तते। अस्तु किं तेन इति चेत् सामानाधिकरण्यं वर्तते इति कृत्वा अत्र अभेदः वर्णनीयः। अन्यथा वर्णयितुं शक्यते इति केचन वदन्ति, किन्तु तत्सर्वं न सङ्गच्छति। कारणम् इदमेव, मुख्यार्थस्य बाधे एव खलु लक्ष्यार्थस्य स्वीकारः, गौणार्थस्य स्वीकारः सति मुख्यार्थसम्भवे। मुख्यार्थो नाम तात्पर्यविषयीभूतार्थः।
सति मुख्यार्थे संभवति, अन्यः अर्थः न गृह्यते। तर्हि अभेदः कथमत्र बोध्यते? सामानाधिकरण्यात् पदार्थयोः ऐक्यं वक्तव्यं। तथा च तत्र एवं सम्बन्धं वर्णयन्ति, सम्बन्धत्रयमत्र अपेक्षितं भवति। सामानाधिकरण्यं, विशेषणविशेष्यभावः, लक्ष्यलक्षणभावश्च इति सम्बन्धत्रयम्। सामानाधिकरण्यम् इदानीम् उक्तं, भिन्नप्रवृत्तिनिमित्तयोः शब्दयोः एकस्मिन् अर्थे वृत्तिरेव सामानाधिकरण्यम् इत्युच्यते। विशेषणविशेष्यता अपि वर्तते। तत्त्वं पदार्थयोः विशेषणविशेष्यभावः। अस्य कोऽर्थः? यद् विशेषणं व्यावर्तकं, विशेष्यं व्यावर्त्यं। तर्हि किमत्र विशेषणं भवति, किमत्र विशेष्यं भवति इत्युक्तौ उभयथापि भवति। अपेक्षावशात् उभयमपि विशेषणम्, उभयमपि विशेष्यम्, उभयमपि व्यावर्तकम्, उभयमपि व्यावर्त्यं। कथम्? एकं पदं व्यावर्तकं चेत् एकः पदार्थः व्यावर्तकश्चेत् अपरः व्यावर्त्यः भवति। त्वं तदेव, तत् त्वमेव। विशेषणं हि व्यावृत्तिं जनयति। तर्हि अत्र किं करोति? त्वं तदेव इत्युक्तौ अन्यन्न, अन्यस्माद् व्यावृत्तिः क्रियते। एवं तत् त्वमेव। एवञ्च अनयोः व्यावर्तकत्वात् विशेषणविशेष्यभावः। किन्तु एवमपि अत्र किमस्ति? विरोधः। तत्त्वं पदार्थयोः जीवब्रह्मणोः ऐक्यं भवितुं नार्हति। तत्कुतः? पदार्थयोः परस्परं विरोधात् अभेदेन अन्वये योग्यता नास्ति। कथम् इत्युक्तौ, इदानीं तत्पदार्थः ब्रह्म, तदेव ईश्वरः, एवं त्वं पदार्थः जीवः इत्युक्तम्। किम् अनयोः परस्परम् अभेदः भवितुम् अर्हति वा? नार्हति इति प्रतिभाति। कुतः? यतः तत्पदार्थस्य ब्रह्मणः अथवा ईश्वरस्य स्वरूपं पश्यामः, सर्वज्ञः सर्वशक्तः जगत्कारणम् एतादृशः तत्पदार्थः। त्वं पदार्थस्य जीवस्य स्वरूपं पश्यामश्चेत् कथं वर्तते इत्युक्तौ, अयं तु संसारी, कर्ता भोक्ता, अल्पज्ञः अल्पशक्तः। अतः अनयोः परस्परं विरोधः, जीवेश्वरयोः परस्परं विरोधः अस्ति। एवञ्च विरुद्धधर्माक्रान्तत्वादेव अनयोः ऐक्यं भवितुं नार्हति। अतः किं करणीयम् इत्युक्तौ, एवं कश्चन पूर्वपक्षः तत्र भवति, अभेदस्य असम्भवात् कथञ्चित् अन्यः अर्थः अस्य वर्णनीयः। अन्यः अर्थः कथं भवति? बहुधा भवति। इदानीं तत्त्वमसि इति वर्तते, तत्र तत् इति प्रथमान्तं पदमिति कुतः ग्राह्यं? लुप्तषष्ठीकम् इति वक्तुं शक्यते। तदानीं किं भवति? तस्य त्वम्। एवं सप्तमी यदि स्वीक्रियते, तस्मिन् त्वम्। यदि पञ्चमी स्वीक्रियते, तर्हि तस्मात् त्वम्। एवञ्च एताः विभक्तयः यदा स्वीकृताः तदा तु अभेदः नास्ति। एवञ्च अभेदं वारयितुम् एषा गतिः आश्रयणीया। अथवा अत्र स्तुतिः कर्तव्या, स्तुतिः कृता इति वक्तव्यम्। कथम्? एवं लोके उच्यते खलु, स्तुतौ क्रियमाणायां त्वमेव शूरः त्वं सिंहः इत्युच्यते। माणवकमुद्दिश्य प्रशंसार्थं त्वं सिंहः इत्युच्यते। तावता सिंहमाणवकयोः ऐक्यं भवितुमेव नार्हति। तद्वदिहापि त्वं तदसि इत्यस्य कोऽर्थः? केवलं प्रशंसा क्रियते। एवम् अन्ये अनेके पक्षाः सन्ति, तथा च अत्र अभेदः भवितुं नार्हति, अन्यः अर्थः वर्णनीयः इति। किन्तु वेदान्तिभिः किं क्रियते? जीवेश्वरयोः अथवा जीवब्रह्मणोः अभेदः इत्युक्तौ यत् पदद्वयं पूर्वमुक्तं तस्य यदर्थद्वयम्, अर्थात् द्वौ अर्थौ, तौ न वाच्यार्थौ किन्तु लक्ष्यार्थौ। एवञ्च वाच्यार्थयोः अभेदः न बोध्यते, किन्तु लक्ष्यार्थयोरभेदः। वाच्यार्थयोः विरोधः अस्ति इति वयम् अङ्गीकुर्मः,
विरोधः यदा परिस्फुरति तदानीमेव लक्ष्यार्थः स्वीक्रियते। अत एव संक्षेपशारीरककाराः एवं वदन्ति कथमत्र बोधः सामानाधिकरण्यमत्र भवति प्राथम्यभागन्वयः पश्चादेव विशेषणेतरतया पश्चाद् विरोधोद्भवः। अर्थात प्रथमं सामानाधिकरण्यबुद्धिः तेन प्रागुक्तरीत्या विशेषविशेषणभावः अनन्तरम् एवं परस्परं विशेषविशेषणभावः अर्थात् त्वं तदेव तत्त्वमेव इति अभेदः भवितुं नार्हति विरोधात्। तदा किं कर्तव्यम् इत्युक्तौ लक्ष्यार्थः स्वीक्रियते मुख्यार्थं परित्यज्य। कथं कः लक्ष्यार्थः का अत्र लक्षणा इति चेत् प्रसिद्धा लक्षणा त्रिविधा इति तत्र जहल्लक्षणा अजहल्लक्षणा एवं जहदजहल्लक्षणा इति। जहल्लक्षणा इति तु जहल्लक्षणायाः उदाहरणं प्रसिद्धमेव वर्तते यत्र शक्यसम्बन्धो लक्षणा यत्र शक्यार्थं सर्वात्मना परित्यज्य लक्ष्यार्थमात्रं बोध्यते सा लक्षणा भवति जहल्लक्षणा। जहत्स्वार्था इति वा उच्यते। यथा गङ्गायां घोषः तत्र गङ्गापदेन यः गङ्गापदस्य यः वाच्यार्थः अस्ति तीरमिति प्रवाह इति तं शक्यार्थं सर्वात्मना परित्यज्य लक्ष्यार्थः अन्यः स्वीक्रियते गङ्गा तीरमिति। एवञ्च इदं भवति जहल्लक्षणायाः उदाहरणम्। इदमपि प्रकृते न विवक्षितम् अर्थात् अनया लक्षणया प्रकृते निर्वाहो न भवति। अजहल्लक्षणा इति अपरा वर्तते तत्र तु शक्यार्थेन सह लक्ष्यार्थोऽपि बोध्यते शक्यार्थविशिष्टतया लक्ष्यार्थः बोध्यते। कथमित्युक्तौ प्रसिद्धमपि इदमपि उदाहरणं प्रसिद्धं शोणो धावति। शोणो धावति इत्यस्य अर्थः कः? तदानीं शोणः इति कश्चन वर्णः केवलं वर्णः कथं वा धावेत्? विवक्षितार्थः कः? शोणवर्णविशिष्टः अश्वः धावति। एवञ्च शोणपदम् इह गुणवाचकं सदपि गुणविशिष्टद्रव्यवाचकं भवति शोणविशिष्टः अश्वः धावति। इयं भवति अजहल्लक्षणा। अनन्तरं जहदजहल्लक्षणा अथवा अस्याः एव नामान्तरं भवति भागत्यागलक्षणा इत्यपि। भागलक्षणा इत्यपि उच्यते इयमेव। अस्य कोऽर्थः? यत्र शक्यार्थैकदेशः परित्यज्यते तत्र इयं लक्षणा। शक्यार्थ एकदेशपरित्यागेन एकदेशस्य तथैव अवशेषः तत्र भवति इयं लक्षणा। अत एव भागत्यागलक्षणा भागस्य त्यागः। तत् कथं भवति इत्युक्तौ प्रागेकं वाक्यम् उक्तं सोऽयं देवदत्तः इति। अत्र किं वर्तते? सः अयं देवदत्तः। अत्र यथा पूर्वस्मिन् वाक्ये तत् त्वम् इति पदद्वयं तद्वदिह सः अयम् इति पदद्वयं। तत्र सः इत्यत्र तत्पेदने किमुच्यते? यत् परोक्षं तद्देश तत्कालवैशिष्ट्यम्। पूर्वस्मिन् देशे पूर्वस्मिन् काले कश्चन पुरुषः दृष्टः आसीत् सः देवदत्तः इति। तत्र तद्देश तत्कालवैशिष्ट्यबोधनार्थं सः इति पदं प्रयुज्यते। इदानीं स एव वर्तते पुरतः देवदत्तः एतद्देशे वर्तते एतत्काले वर्तते तत् एतद्देश एतत्कालवैशिष्ट्यं बोधयितुम् अयम् इति शब्दः प्रयुक्तः। किन्तु तद्देश तत्कालविशिष्टस्य देवदत्तस्य एतद्देश एतत्कालविशिष्टदेवदत्तेन अभेदः भवितुं नार्हति। कुतो नार्हति? परस्परं विरोधात्। तद्देश तत्कालविशिष्टत्वम् एतद्देश एतत्कालविशिष्टत्वम्। किन्तु अत्र किमर्थते? देवदत्तस्वरूपमात्रे भेदो नास्ति। तत्स्वरूपमात्रम् अभिप्रेत्य इदं वाक्यं प्रयुक्तं वर्तते। अतः विरोधः वर्तते चेदपि सः विरोधः कस्मिन् अंशे इति द्रष्टव्यम्। सर्वात्मना विरोधो नास्ति। केवलं देवदत्तस्वरूपे न कोऽपि विरोधः। विरोधस्तु वर्तते विशेषणांशे। अतः विशेष्यं तथैव तिष्ठति। विशेष्यरूपः अर्थः तथैव तिष्ठति।
तस्य एकस्मिन् भागे अर्थात विशेषणरूपः सः भागः, सः भागः परित्यज्यते, विशेषणांशः परित्यज्यते उभयत्रापि। तद्देश तत्कालवैशिष्ट्यं तत्र त्यज्यते, अत्र एतद्देशे एतत्कालवैशिष्ट्यं त्यज्यते। उभयत्रापि विशेषणांशस्य त्यागे सति किम् अवशिष्यते इति चेत् विशिष्टे अर्थे केवलमिदानीं विशेष्यमात्रम् अवशिष्यते। किं तद् विशेष्यमात्रं? केवलदेवदत्तस्वरूपम्। तस्मिन् स्वरूपे तु न कोऽपि भेदः। अतः अत्र जह दजः लक्षणया निर्वाहो भवति। एवमेव तत्त्वमसि इति वाक्येपि जह दजः लक्षणया निर्वाहः कर्तव्यः। कथं? तत्पदस्य अर्थः भवति, आदौ वाक्यार्थः उच्यते, तत्पदस्य अर्थः भवति सर्वज्ञत्व सर्वशक्तत्वादि विशिष्टं चैतन्यम्। एवमेव त्वं पदस्य अर्थः शक्यार्थो भवति एतद्देश अल्पज्ञत्व अल्पशक्तत्वादि विशिष्टं चैतन्यम्। अत्र प्रागुक्तरीत्या विरोधः यद्यपि वर्तते, किन्तु कुत्र वर्तते? विशेषणांशे विरोधः। अतः किं कर्तव्यं? विशेषणांशः त्यक्तव्यः। सर्वज्ञत्वादिकं तदपि विशेषणं त्यक्तव्यम्, एवमेव अल्पज्ञत्वादिकमपि विशेषणं त्यक्तव्यम्। उभयत्रापि विशेषणत्यागे किम् अवशिष्टं? केवलं विशेष्यमात्रमवशिष्टं। किं तत्? चैतन्यमात्रम्। एवञ्च चैतन्यमात्रम् इति यत् स्वरूपं वर्तते तस्मिन् अंशे न कोऽपि विरोधः। उभयत्रापि विशेष्यभूतः अर्थः वर्तते यच्चैतन्यं, तत्र तु विरोधाभावात् तद् केवलं चैतन्यमेव इह वाक्यार्थो भवति। तस्मात् तत्त्वमसि वाक्येन जीवब्रह्मणोः ऐक्यं बोध्यते इत्युक्तौ उक्तरीत्या लक्ष्यार्थयोः अर्थात् निर्विशेषचैतन्यभूतयोः एव अभेदः। अत्र अनेके आक्षेपाः भवितुमर्हन्ति, किन्तु इह तात्पर्यं तु ऐक्ये वर्तते इति कृत्वा ते आक्षेपाः निरसनीयाः। यतः एवं तत्र प्रागुक्तरीत्या ऐक्यस्य असम्भवात् कथञ्चित् अन्यः अर्थः वर्णनीयः। भेदबोधकानि वाक्यानि श्रुतौ अपि श्रूयन्ते, स्मृतौ अपि सन्ति। यथा द्वासुपर्णा सविजा सखाय इत्यत्र द्वित्वं श्रूयते। द्वौ सुपर्णौ इत्युक्तौ द्वौ जीवेश्वरौ इत्यर्थः। तथा च श्रुत्या एव जीवेश्वरयोर्भेदः श्रावितः। स्मृतौ अपि द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च इति क्षरस्सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते इति जीवब्रह्मणोः भेदः उक्तः। श्रुतिं स्मृतिं वा विहाय केवलम् अनुमानेन पश्यामश्चेदपि तत्रापि जीवेश्वरौ परस्परं भिन्नौ। कुतः? विरुद्धधर्माक्रान्तत्वात्। ययोर्विरुद्धधर्मः न तयोरैक्यं। यथा अग्निजलयोः, तत्र एकत्र शीतत्वम् अपरत्र उष्णत्वम्। एवञ्च विरुद्धधर्माक्रान्तत्वात् अनयोः ऐक्यं न भवति। तद्वत् जीवेश्वरयोरपि इति आक्षेपः कृतः। किन्तु अयं सर्वोऽपि आक्षेपः कदा भवति इति विचार्यमाणे केवलं वाच्यार्थस्वीकारे। अस्माभिः वाच्यार्थः न स्वीक्रियते, लक्ष्यार्थः स्वीक्रियते। तथापि प्रत्यक्षादिना विरोधः यः वर्तते सः कथं परिह्रियते इत्युक्तौ प्रत्यक्षं वा अनुमानं वा श्रुत्यपेक्षया दुर्बलं। यद्यत् प्रत्यक्षं तत्सर्वं प्रमाणमिति नियमो नास्ति। अतएव बहुत्र प्रत्यक्षप्रमाणदृष्टस्यापि अर्थस्य बाधा। यथा चन्द्रः कश्चन परिच्छिन्नः, परिच्छिन्ने देशे दृश्यमानः, तस्य स्वरूपं लघु इति वयं चिन्तयामः, तथा दृश्यते चन्द्रः। किन्तु शास्त्रेण तस्य चन्द्रस्य महत्परिमाणं बोध्यते। इदानीं प्रत्यक्षेण तस्य अल्पं परिमाणं ज्ञायते, शास्त्रेण महत्परिमाणं बोध्यते, तर्हि परस्परं विरोधात् किमत्र कर्तव्यम् इति चेत् शास्त्रस्य प्राबल्यात् प्रत्यक्षमत्र बाध्यते। एवं बहुत्र
प्रत्यक्षं शास्त्रेण बाध्यते। तत् शास्त्रमेव कुतः स्वीकर्तव्यम् इत्यपि प्रश्नः स्यात्, किन्तु शास्त्रं तु परमप्रमाणं, तत्र सुतरां कस्यापि दोषस्य प्रसक्तिरेव नास्ति। प्रत्यक्षं तु शङ्कितदोषम् इति कृत्वा प्रत्यक्षेण भेदः अवगम्यते चेदपि परमप्रमाणभूतया श्रुत्या सः भेदः बाध्यते। तत्र एकः न्यायः प्रयुक्तः सविशेषणैः इति, अर्थात् सविशेषणैः विधिनिषेधौ विशेषणमुपक्रामतः सति विशेष्ये बाधे। प्रागुक्तरीत्या विशेष्ये बाधा वर्तते इति कारणेन योऽयं विरुद्धः अंशः वर्तते विशेषणे सः तत्र परित्यज्यते। एवम् अनुमानमपि न प्रमाणम् इत्युच्यते। जीवेश्वरो भिन्नौ इति प्रतिज्ञां कृत्वा ये हेतवः तत्र उपन्यस्यन्ते, अनुमानमपि श्रुत्यपेक्षया दुर्बलम्, अतः तदपि न गृह्यते। अनन्तरम् आगमान्तरविरोधः इत्यपि उक्तम्, अर्थात् क्वचित् श्रुतौ स्मृतौ वा भेदः श्रूयते खलु, तर्हि शास्त्रेणैव भेदोऽपि श्रूयते अभेदोऽपि श्रूयते। कुतः भेदः ग्राह्यः इत्युक्तौ सत्यं भेदोऽपि श्रूयते, किन्तु यत्र भेदः श्रूयते तत्र शास्त्रस्य तात्पर्यं नास्ति। अभेदस्तु श्रुत्या तात्पर्येण बोध्यते। एवञ्च द्वयोर्मध्ये क्वचित् भेदः श्रूयते क्वचित् अभेदः, तर्हि अत्र किं ग्राह्यम् इत्युक्तौ भेदवादिवाक्यानां स्वार्थे तात्पर्यं नास्ति। उपासनबोधनार्थं वा विषयान्तरं बोधयितुं वा तद्वाक्यं प्रवृत्तम्। अभेदवादिवाक्यानां तु स्वार्थे तात्पर्यं वर्तते। तस्मात् परस्परं विरोधे सति किमत्र ग्राह्यम् इति चेत् एवं वर्तते न्यायः, तत्परातत्परवाक्ययोर्मध्ये तत्परं वाक्यं बलीयः। अर्थात् एकस्य वाक्यस्य स्वार्थे तात्पर्यम् अस्ति, अन्यस्य वाक्यस्य स्वार्थे तात्पर्यं नास्ति, अन्यः अर्थः बोध्यते, तर्हि यस्य स्वार्थे तात्पर्यं वर्तते तदनुसारं वाक्यस्य अर्थः वर्णनीयः। एवञ्च अभेदः श्रुत्या तात्पर्येण बोध्यते इति कृत्वा सः अर्थः तथैव स्वीकर्तव्यः। एवञ्च तत्त्वमसि इति वाक्येन अभेदः एव बोध्यते जहदजहल्लक्षणया, तदेव भागत्यागलक्षणया इत्युक्तम्। अनन्तरं तत्त्वमसि वाक्यमुद्दिश्य शास्त्रे महान् विचारः क्रियते। कुतः? भेदः इति तु इतरेषु दर्शनेषु स्वीकृत एव। लौकिकाः अन्ये बहवः दार्शनिकाः जीवब्रह्मणोः भेदं स्वीकुर्वन्ति। तद् युक्तमिति आपाततः प्रतिभात्यपि, किन्तु विचार्यमाणे, श्रुत्या विचार्यमाणे, इदं हि शास्त्रं श्रुतिप्रमाणकम्, श्रुत्या विचार्यमाणे अभेदः तिष्ठति। अतः स एव ग्राह्यः। तथा च तत्त्वमसि इति वाक्यं जहदजहल्लक्षणया जीवब्रह्मणोः ऐक्यं बोधयति इति स्थितम्। वस्तुतः इदं वाक्यं छान्दोग्योपनिषदि वर्तते, तथापि प्राधान्यादादौ एव अस्य वाक्यस्य अर्थः वर्णितः। अनन्तरं पूर्वमपि ऋग्वेदेपि ऐतरेयोपनिषदि तत्र विद्यमानं महावाक्यं भवति प्रज्ञानं ब्रह्म। कथं तस्य प्रसक्तिः इत्युक्तौ तत्र तृतीयाध्याये एवं प्रसक्तिर्वर्तते, कोऽयमात्मेति वयमुपास्महे कतरस्य आत्मा इति मुमुक्षूणां परस्परं संवादः तत्र दर्शितः। तथा दर्शयित्वा तत्र सर्वाण्यैवैतानि प्रज्ञानस्य नामधेयानि भवन्ति इत्युक्तौ अनेकाः वृत्तयः तत्र दर्शिताः, येन वा पश्यति, येन वा शृणोति इत्यादिना। तदानीं येन वा पश्यति, येन वा शृणोति इत्यादिना वाक्येन कः अर्थः उक्तो भवति इत्युक्तौ प्रज्ञानशब्दस्य अर्थः कः? प्रज्ञानं ब्रह्म इति वर्तते। किं नाम तत् प्रज्ञानम् इत्युक्तौ कश्चन पुरुषः पश्यति, शृणोति, एवम् अन्येन इन्द्रियेण अन्यदन्यज्ञानं प्राप्नोति। तत्र ज्ञानानि भिद्यन्ते चेदपि कथं भिद्यन्ते? वृत्तयः भिद्यन्ते। वृत्तिषु प्रतिबिम्बितं चैतन्यं तु एकमेव।
वृत्तौ प्रतिबिम्बितं चैतन्यमेव ज्ञानम् इत्युच्यते। ज्ञानं भिद्यते इत्यस्य अयमेव अर्थः। वृत्तयः भिद्यन्ते, सर्वासु वृत्तिषु प्रतिबिम्बितं चैतन्यम् एकमेव, सम्यदेशा न भिद्यते इत्युच्यते विद्यारण्यमुनिभिः। शब्दस्पर्शादयो वेद्या वैचित्र्या जागरे पृथक् ततो विभक्तात् संवित ऐकरूप्यान् न भिद्यते। घटज्ञानं पटज्ञानम् एवं तत्तत् पूर्वविषयकं ज्ञानं। तथैव इदं श्रोत्रेन्द्रेण जायमानं ज्ञानं, श्रावणं प्रत्यक्षम्, अपरं चाक्षुषं प्रत्यक्षं, चाक्षुषं ज्ञानं, श्रावणं ज्ञानम्। एवञ्च यावन्ति ज्ञानानि वयं निर्दिशामः तेषु सर्वेष्वपि ज्ञानेषु यत् केवलं चैतन्यं वर्तते अभिद्यमानं, वृत्तिषु भिद्यमानास्वपि अभिद्यमानं यत् केवलं चैतन्यं वर्तते तदेव प्रज्ञानम् इत्युच्यते। अत एव तत्र सर्वाण्यैवैतानि प्रज्ञानस्य नामधेयानि भवन्ति। यानि अन्यानि ज्ञानानि लोके प्रसिद्धानि तानि सर्वाण्यपि वृत्तिरूपाणि, वस्तुगत्या तु तत्र प्रतिबिम्बितं चैतन्यम् एकमेव, तदेव प्रज्ञानम्। तत्र ब्रह्म इत्यस्य कोऽर्थः इत्युक्तौ यावन्तः जीवाः लोके दृश्यन्ते आब्रह्मस्तम्भपर्यन्तं सर्वेष्वपि तेषु जीवेषु एकं तत्त्वम् अखण्डं वर्तते। उपाधौ भिद्यमानेपि किञ्चिदेकं तत्त्वं सर्वत्र अभिद्यमानं वर्तते, तदेव अस्ति केवलं चैतन्यम्। तत्र एष ब्रह्मा इत्यादिना वर्तते ऐतरेयोपनिषदि। चतुर्मुखः इन्द्रः, अन्ये देवाः, यावन्तः देवाः, यावन्तः मनुष्याः, सर्वेष्वपि जीवेषु तत्र औपाधिकं जीवभेदमादाय भेदः व्यवह्रियते, वस्तुगत्या चैतन्यं तु एकमेव। अतः तदेव ब्रह्म। अर्थात् जीवरूपेण नाना जीवेषु भासमानेषु सत्सु तेषु सर्वेष्वपि अधिष्ठानतया अनुगतं यदेकं केवलं चैतन्यं तदेव ब्रह्म। एवञ्च प्रज्ञानं ब्रह्म इत्यस्य का अर्थः उक्तः भवति? प्रज्ञानम् इत्युक्तौ चाक्षुषादि ज्ञानैरुपलक्षितं यत् केवलं चैतन्यं, केवलं चैतन्यम्, अत्र भेदो न भवति। तथैव जीवेषु बहुषु विद्यमानेषु तत्स्वपि यत् केवलं चैतन्यं, तत्रापि भेदो नास्ति। अतः केवलचैतन्ये भेदाभावात् तदेव केवलं चैतन्यम् इह प्रज्ञानं ब्रह्म इति वाक्यस्य अर्थः। ततः यजुर्वेदे बृहदारण्यके उपनिषदि श्रूयते अहं ब्रह्मास्मि इति। अत्रापि तथैव अहम् इति पदेन जीवः बोध्यते, ब्रह्म इति पदेन ब्रह्म, निर्विशेषं ब्रह्म। अहं ब्रह्म इत्यस्य का अर्थः भवति? अहम् इति शब्दः कुत्र प्रयुज्यते लोके? प्रत्यगात्मनि प्रयुज्यते। अर्थात् लोकरीत्या अहं स्थूलः, अहं काणः इत्येवं बहुविधाः अनुभवाः जायन्ते। तत्र सर्वस्यापि अन्तः कश्चन वर्तते। यत्र यत्र आन्तर्यं वर्तते तत्र आत्मशब्दः प्रयुज्यते। तदेव प्रत्यक्तत्वम् इत्युच्यते। शरीरं, तदपेक्षया प्राणः, तदपेक्षया अन्तःकरणम्। एवञ्च एतदपि कस्याञ्चित् दशायाम् आत्मा भवति, किन्तु विचार्यमाणे तेषाम् आत्मत्वं हीयते। अन्तःकरणपर्यन्तम् आगतम्। अन्तःकरणमपि न आत्मा, स्वतो जडत्वात्। तर्हि आत्मा कः? यः एतेभ्यः सर्वेभ्यः अन्तःकरण इन्द्रिय प्राणादिभ्यः भिन्नः, किन्तु तेषु सर्वेषु सत्तास्फूर्तिप्रदायकतया अनुगतः सः आत्मा। अत एव तैत्तरीयोपनिषदि ब्रह्म पुच्छं प्रतिष्ठा इत्युक्तम्। सर्वस्यापि आधारः, किन्तु सर्वस्मात् भिन्नः यः सर्वान्तरः सः आत्मा। एवञ्च देहेन्द्रियाद्यपेक्षया यः आन्तरः जीवः सः आत्मा। स एव अहं शब्देन तत्र उक्तः। ब्रह्म इति पदस्य कः अर्थः इति चेत् यत् केवलं ब्रह्म, जगत्कारणं चेदपि तत्र जगत्कारणत्वादिधर्माणाम् अभावे
यत् केवलं ब्रह्म अवशिष्यते तद् ब्रह्म। तथा च अहं ब्रह्म इत्यस्यापि उभाभ्यां पदाभ्यां यः अर्थः वाच्यार्थः अवगतः तस्मिन् वाच्यार्थे विशेषणांशं परित्यज्य केवलं विशेष्यरूपः अर्थः स्वीकर्तव्यः, तदा तत् केवलं चैतन्यं भवति, तत्रापि भेदो नास्ति। अनन्तरं सामवेदीय छान्दोग्योपनिषदः वाक्यं यत् तत्त्वमसि इति तस्यापि अर्थः वर्णितः। एवमेव माण्डुक्योपनिषदि श्रूयते अयमात्मा ब्रह्म, अयम् आत्मा। अत्र अयम् आत्मा इति पदेन जीवः उच्यते। आत्मा इति पदस्य अर्थः उक्तः। अयम् इति पदस्य को अर्थः? स्वप्रकाशत्वम् अपरोक्षत्वञ्च अयम् इति पदेन उच्यते। आत्मा स्वप्रकाशः, स्वप्रकाश इत्यस्यापि को अर्थः इत्युक्तौ इतरेषु ग्रन्थेषु विस्तरेण अयम् अर्थः विचारितः। एतावद् वक्तुं शक्यते अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वम् इति। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वम्। आत्मा वेद्यः न भवति, यथा घटादयः वेद्याः अवेद्यः, किन्तु अवेद्यत्वमात्रेण सः परोक्षोर्भवति। यथा इदानीं पर्वते वह्निः, तत्र परोक्षत्वं वर्तते, तत्र वेद्यत्वं नास्ति इति कारणेन परोक्षत्वं वर्तते, किन्तु आत्मा न वेद्यः तथापि न परोक्षः। एवञ्च न वेद्यः किन्तु अवेद्यः अपरोक्षव्यवहारयोग्यः। यथा घटादयः, घटादिषु किं भवति? स्वतः प्रकाशाभावात् ते घटादयः अधिष्ठानभूतचैतन्येनैव प्रकाशिता भवन्ति, परप्रकाश्यत्वम्। आत्मा तु स्वप्रकाशः। अतः तत्र अयमात्मा ब्रह्म इत्यस्मिन् वाक्ये अयमिति इदं शब्देन स्वप्रकाशत्वम् उच्यते। तथैव अपरोक्षत्वं, स्वप्रकाशत्वादेव स्वप्रकाशः आत्मा, तस्मादेव इन्द्रिय अविषयस्सन्नपि सः आत्मा अपरोक्षो भवति, इन्द्रियविषयत्वं नास्ति। अनन्तरं ब्रह्म इति पदं वर्तते। अयमात्मा ब्रह्म, ब्रह्म इति पदस्यापि अर्थः प्राग्वर्णितः। कः अर्थः? तत्र देशकालादिपरिच्छेदरहितं यद्बृहद्वस्तु, यदेव जगतः उपादानं, यदेव जगतः अधिष्ठानं तद्ब्रह्म। एवञ्च अयमात्मा ब्रह्म इत्यनेन अत्रापि प्रागुक्तरीत्या अस्मिन् देहे स्थितः जीवः देहाद्युपादिवशादेव अस्य यत् अल्पज्ञत्वादिकं वा अन्यद्वा विशेषणम् आगतं तत्सर्वं परित्यक्तव्यम्। एवं ब्रह्म यत् सर्वस्यापि जगतः कारणं, कारणं सदपि तत्र विद्यमानाः कारणत्वादयो धर्माः हेयाः। एवं सर्वज्ञत्वं सर्वशक्तत्वं यावन्तः धर्माः ब्रह्मणः जगत्सृष्ट्यादि व्यवहाराय अपेक्षिताः सन्ति, ते सर्वेप्यर्थाः वाच्यार्थस्वीकारदशायां तिष्ठन्ति। यदा तु वाच्यार्थे विशेषणांशः परित्यज्यते तदा अत्रापि केवलं चैतन्यम् अवशिष्यते। तथा च केवलं चैतन्यम् इति इमम् अर्थं मनसि निधाय शास्त्रेण जीवब्रह्मणोः ऐक्यं बोध्यते। अत एव अत्र बहूनां भ्रान्तिर्भवति, कथं जीवब्रह्मणोरैक्यं परस्परविरुद्धधर्मत्वात् इति आपाततः अनेके प्रश्नाः भवन्ति। किन्तु शास्त्रस्य गतिः कथम् इति चिन्तनीयम्। शास्त्रं तु विशिष्टयोरेव ऐक्यं न बोधयति। शास्त्रेण बोधितमिति कृत्वा तर्हि तत्र शक्यार्थः, शक्यार्थे विरोधः, लक्षण इत्यादिकं सर्वम् अपरित्यज्य न बोध्यते। विचारः कृतः तत्र शास्त्रेणैव बोधितम्, अतः अङ्गीकरणीयमिति न। यत् शास्त्रं जीवब्रह्मणोः ऐक्यं बोधयति तदेव शास्त्रं तयोः जीवब्रह्मणोः स्वरूपमपि बोधयति। तदेव पूर्वम् अवान्तरवाक्यम् इत्युक्तम्। अतः तत् तथैव वर्णनीयम्, अन्यथा किं भवति? कश्चिदेवं वदेत्, शास्त्रेण खलु अभेदः बोध्यते, भवद्भिः किमुच्यते? शास्त्रस्य प्रबलप्रमाणत्वात् यद्वा भवतु, विशिष्टं वा शुद्धं वा यद्वा भवतु, शास्त्रेण बोधितं खलु, तर्हि विशिष्टयोरेव जीवब्रह्मणोः अभेदः स्वीक्रियताम्।
तथा न। कुतः? कम अर्थम अभिप्रेत्य शास्त्रेण अर्थः बोधितः, सः विचारणीयः। अत एव एवमेकं वाक्यं वर्तते, शेनेन यजेत इति। शेनेन यजेत इत्यस्य कोऽर्थः? शेनः नाम पक्षी इति सर्वे जानन्ति। तत्र यागः कर्तव्यः। यागः इत्युक्तौ देवतोद्देशेन द्रव्यत्यागः यागः। एकं द्रव्यं किञ्चित् अपेक्षितं। किं तद्द्रव्यं? वाक्यमेव बोधयति, शेनः। तर्हि कश्चित् कथं वाक्यार्थं वदेत् इत्युक्तौ शेनर् पक्षी अत्र द्रव्यम्। तथा च अत्र हिंसा भवति, शेनपक्षिणः हिंसा कृता भवति, तस्मात् अयुक्तार्थम् एतद्वाक्यम् इति कश्चिदेवं रीत्या आक्षेपं कुर्यात्। आक्षेपः बहुधा भवन्ति, अयं खलु विचित्रः कश्चन आक्षेपः। तदा किं कर्तव्यं तत्र? न शास्त्रेण इव हिंसा अनुमता वर्तते, अतः यत्र क्वापि, अर्थात् पशुवधः अपि शास्त्रे उक्तः वर्तते, तस्मात् पक्षिवधः अपि तत्र भवितुम् अर्हति, अयं दोषो न इति न, एवम् अर्थः न वर्णनीयः। कथं तर्हि वर्णनीयम् इत्युक्तौ शेनेन यजेत इत्यत्र शेनपक्षी नाभिप्रेतः, किन्तु यथा वै शेनो निपत्यादत्ते एवमयं द्विषन्त्रं भ्रातृव्यं निपत्यादत्ते इति श्रुतेः सत्वात् अयं शेनपक्षी न, किन्तु शेन इति यागस्य नामधेयम्। वस्तुगतिम् अनुरुध्यैव अत्र समाधानं वक्तव्यं। शेन इति तु यागस्य नामधेयम्। तद्वदिहापि जीवब्रह्मणोः ऐक्यं महावाक्यैः बोध्यते इत्युक्तौ तथैव विशिष्टयोरेव ऐक्यम् इति तु न। तस्मात् यत् केवलं निर्विशेषम् अखण्डं चैतन्यम् अद्वितीयम् अस्थूलम् अनणु अशब्दम् अस्पर्शं सर्वप्रमाण अविषयभूतं तदेव महावाक्यानाम् अर्थः। तस्य अर्थस्य बोधनायैव सर्वासाम् उपनिषदां प्रवृत्तिः। तैव आत्मैकत्वविद्याप्रतिपत्तये सर्वे वेदान्ता आरभ्यन्ते। अस्तु, इमं विषयम् अद्य अत्रैव परिसमापयामः। सर्वेभ्यः भवद्भ्यः शुभं भवतु।